विश्वादिदेव सवितर्दुरितानि परासुवो यद्भद्रं तन्न आसुवो। ओम शांति शांति शांति। सर्वेभ्यो नमो नमः। इदानीं वयं दीर्घसन्धौ आगच्छामः। तो सूत्रमस्ति तावत् अकः सवर्णे दीर्घः। अकः सवर्णे दीर्घः। पश्यन्तु तावत् अकः अक् इति प्रत्याहारः। अक् प्रत्याहारेण के गृह्यन्ते? अकारः, इकारः, उकारः, ऋकारः, ऋकारः। तो चत्वारः अक्। एतेषां कदा भवति दीर्घः? अकारस्थाने, ह्रस्वकारस्थाने दीर्घ आकारः कदा भवति? तत्र नियमः अस्ति। दीर्घत्वम् अस्ति तत्रापि। दीर्घत्वं, गौरवत्वं, यशप्राप्तिः कदा भवति? यदा किं भवति? परस्परं सन्धिः भवति। परस्परं विचारधारा एका भवति। परस्परं अस्माकं राष्ट्रं, राष्ट्राय अस्माभिः सर्वं करणीयं, मिलित्वा करणीयं, एकीभूय करणीयं। तस्य तेन किं भवति? तस्य फलं किं? तस्य फलम् अस्माकं राष्ट्रं परमवैभवपूर्णं, परं वैभवम् अस्माकं राष्ट्रं भवति। अतः परस्परं मिलित्वा एकीभूय अस्माभिः प्रयत्नः करणीयः। तदर्थम् अस्माकं तथा तावान् प्रयासः भवेत्। यथा पाणिनिना दीर्घत्वं कथं भवति? दीर्घत्वं दृढता, अर्थात् तस्य सर्वप्रकारेण समर्थत्वं। ह्रस्वस्थाने दीर्घः कदा भवति? तर्हि नियमः अस्ति। तत् किं भवति? साम्प्रतम् अस्माकं समाजे परस्परं तथा न भवति। भ्रातुः परस्परं भ्रातुः तथा सम्मानपूर्वकं परस्परं मेलनं, परस्परं सहयोगभावना न विद्यते। अतः वयं दीर्घाः न भवामः। पृथक् पृथक् भूत्वा अति लघुतमाः, इदानीं लघुतमरूपेण वयं तिष्ठामः। अतः भ्रातृभावः, आदरभावः, तथा अस्माकं समाजः कथं सुदृढं भवेत् इति अस्माकं मनसि भावना तथा नास्ति। परम् आचार्यपाणिनिना अनेन सूत्रेणापि सन्धिमाध्यमेन कथं भवान् दृढः भवितुमर्हति, कथं भवान् दीर्घः भवितुमर्हति इति अस्ति। परस्परम् आत्मनः परिवारे तथा सुदृढतमा स्थितिः कथं भवितुमर्हति इति अस्माकं चिन्तनं भवेत्। तत्र सर्वप्रथमं किमस्ति? ये सोदराः तेषु परस्परं स्नेहाधिक्यं भवेत्। सोदरेषु स्नेहभावः उचितः भवति चेत् अग्रे अस्माकं सम्मानः अग्रे भवितुमर्हति। यदा वयं सोदराः एव एकत्र न तिष्ठामः, एकमतयः न भवामः, तर्हि अग्रे कथं किमपि भवितुं नार्हति। अतः पाणिनिना समाजसंरचनानिमित्तम् अस्मिन् सूत्रे सर्वं समुपवर्णितं। पश्यन्तु भवन्तः, अकः सवर्णे दीर्घः।
अकस्सवर्णे च परे पूर्वपरयोः दीर्घ एकादेशः स्यात् दैत्यारिः। यदि दीर्घत्वं भवति तर्हि सः दैत्यारिः एव भवति। दैत्यानाम् अरिः कः भवितुमर्हति? यस्य पुरतः पश्चात् वामतः दक्षिणतः भ्रातरः सन्तिष्ठन्ते उद्यतो भूत्वा सोत्साहिनः अस्माकम् अयं भ्राता, वयम् अस्य सहयोगिनः, वयम् अस्य अनुचराः, वयम् अस्य ज्येष्ठाः, वयम् अस्य कनिष्ठाः। अनेन नानाप्रकारेण यदि सहैव भवामश्चेत् वयं दैत्यारिः, अहं दैत्यारिः। यदि अस्माकं दक्षिणतः वामतः पुरतः पश्चात् कोऽपि नास्ति, भ्राता एव न भवति, तर्हि कथं दैत्यारिः इति प्रयोगः एव, केवलं शास्त्रप्रक्रिया एव एषा। अतः अस्माभिः एकीभूय सङ्घीभूय किमपि यत्नः, कश्चन यत्नः करणीयः अस्माभिः। तथा दैत्यारिः, दैत्यारिः, दैत्य अरिः इति अस्ति। अत्र सूत्रमागतम् अकस्सवर्णे दीर्घः। अकः अर्थात् अकारात् परम् अकारः सवर्णी भवेत्। कश्चन अपरः आगत्य केवलं स्वार्थभावेन वामतः पश्चात् पुरतः अर्थात् दक्षिणतः भवति चेत् सर्वे जानन्ति अयं तु स्वार्थरूपेण। एकः एव एवं भवति, यः सोदरः भ्राता सः निस्वार्थभावेन किमपि कर्तुं शक्नोति, इच्छति, वाञ्छति। अन्ये तु एवमेव भवन्ति। अतः सर्वप्रथमम् अस्माकं बन्धुभावः सुदृढतर अपेक्षते। तो दैत्यारी अत्र तथैव कथितम्। अकारात् परं यदि अकारः भवति तदा दीर्घं, तदा दीर्घसन्धि, नो चेत् दीर्घसन्धि न भवति। अतः सोदरत्वेन अर्थात् राष्ट्रत्वधर्मत्वेन वयं सर्वे माता भूमि पुत्रोऽहं पृथिव्याः इति धिया इति वेदवाक्येन, इति श्रुति निर्देशेन अस्माकं तावत् बलं। यदि माता भूमिः अस्ति चेत् सर्वेपि अस्माकं बान्धवाः। यदि एवं परिकल्पना भवति चेत् इतोपि उत्तमा परिकल्पना। तर्हि सर्वे अस्माकं बान्धवाः मिलित्वा तेन त्यक्तेन भुञ्जीता त्यागभावेन अस्माकं यत् दायित्वं तदनुगुणम् अस्माभिः किमपि करणीयं, तर्हि दैत्यारिः सवर्णः सवर्णे च परे। यदि अच सवर्णी भवति चेत् सवर्णी समानः, समानभावः अर्थात् अकारात् परम् अकारः, इकारात् परम् इकारः, उकारात् परम् उकारः, ऋकारात् परम् ऋकारः भवतु। ऋकारः पूर्वं यदि दीर्घस्ति, ह्रस्वस्ति, प्लुतस्ति भवतु। दीर्घ सामान्यरूपेण ह्रस्वदीर्घ यत्किमपि अस्ति, परमपि सामान्यतया ह्रस्वदीर्घं किमपि अस्ति, उभाभ्यां मेलनं यदा भवति ते दीर्घत्वम् एव तत्र भवति, अवशिष्यते। तो अत्र अग्रे भविष्यति यथा दैत्य अरि, अत्र तो उभयत्र ह्रस्वकारः अस्ति, अत्र दीर्घकारः दैत्यारि इति सिद्धं। श्रीशः पश्यन्तु इदानीं, श्री ईशः उभयत्र दीर्घ ईकारः दीर्घ ईकारः वर्तते, तथापि पूर्वमपि दीर्घः परमपि दीर्घः, उभयोः स्थाने अपि दीर्घ एव आपतति। उत्तमा स्थितिः तु दीर्घस्य एव अस्ति, तर्हि उत्तमा स्थितिः भवति जाता, तदपि दीर्घत्वमेव। तदा न चिन्तनीयं यत् एकः भ्राता अतिसम्पन्नः अपरः अपि सम्पन्नः। सम्पन्न इत्युक्ते व्यापारेण सम्पन्ना, उद्योगेण सम्पन्ना, धनेन सम्पन्ना, सन्तत्या सम्पन्ना, तथा न। यदि सम्पन्ना अस्ति तर्हि सः अपरेण सह उपविश्य सुखेन वार्तालापं न कुर्यात् इति भावः नास्ति। परस्परं सम्बन्धः तु तथैव। यथा कश्चन धनहीनः, काचित् विपत्तिः अस्ति तस्य गृहे, एकः
सुखी सम्पन्नः तर्हि सः तेन सह सम्पर्कं न कुर्यात्। यदि परस्परं सम्पन्नता वर्तते उभाभ्यां गृहे तर्हि तयोः अपि मेलनं न भवेत्, एवं नास्ति। सम्पन्नता अस्ति तदापि परस्परं मेलनं, यदि काचित् विपत्तिः अस्ति तदपि परस्परं मेलनम् इति आवश्यकम् इति निर्देशः अस्ति पाणिनेः। आचार्यपाणिनेः दीर्घ भवति तदापि दीर्घत्वं, ह्रस्व भवति तदापि दीर्घत्वं। तर्हि एकः न्यूनः अपरः सम्पन्नः तदापि सम्पन्नता आयाति। मनोबलं यदा भवति तदा एव सर्वं सम्पन्नतायाः फलम्। यदि मनसा एव कश्चन दुखी भवति चेत्, चिन्ताग्रस्तः भवति चेत् किं भविष्यति, किं तेन धनेन? अतः परस्परं मेलनेन दीर्घत्वम् आयाति, सुखत्वम् आयाति, यशः वर्धते। तत्र यत्किमपि मिलित्वा चिन्तनं भवति तत् सर्वमेव कार्यं सद्यः एव सफली भवितुम् अर्हति, एकाकी किमपि न कर्तुं शक्नोति। अतः परस्परं मेलनस्य सन्धेः तु आवश्यकता अस्ति। सन्धेः व्यवहारः तत्र भिन्नभिन्नरूपेणापि भवद्भिः दृष्टं। सन्धि व्यवहारः कथं पूर्वं जातः इति भवद्भिः दृष्टं तत्सर्वं सन्धिकार्यम्। इदानीं दीर्घकार्यं पश्यन्तु। दीर्घत्वं कदा आयाति? यदा ह्रस्वकारः उभयत्र पूर्वे अपि ह्रस्वकारः परमपि ह्रस्वकारः उभाभ्यां मेलनेन अपि दीर्घाकारः, पूर्वमपि दीर्घ इकारः पश्चादपि दीर्घ इकारः, तदापि दीर्घत्वम् एव अवशिष्यते। अतः सर्वत्रैव मेलनम् अपि तावदेव भवति, तदर्थमेव भवति। अतः श्रीशः विष्णुदयः, विष्णु उदयः। अत्र उकारः ह्रस्वत्वम् अस्ति, पूर्वोकारः ह्रस्व उकारः, पर उकारः ह्रस्व उकारः, अनयोः मेलनेन दीर्घोकारः सञ्जातः विष्णुदयः। होत्री ऋकारः, होत्री ऋकारः अत्रापि ह्रस्व ऋकारः, परमपि ह्रस्व ऋकारः, उभयोः स्थले दीर्घ ऋकारः जायते। अत्रापि एकादेशः एव अस्ति, आदेशफलमस्ति। अत्रापि सन्धेः फलम् आदेशफलम्। अग्रिमं सूत्रमस्ति एङ्गः पदान्तादति, एङ्गः पदान्तादति। अनेनैव प्रकारेण दीर्घसन्धेः अन्यान्यपि उदाहरणानि भवितुमर्हन्ति। उदाहरणानां प्रयोगः भवद्भिः स्वविवेकेन तत्र चिन्तनीयः करणीयश्च। यथा अकारस्य यत्र दीर्घत्वं जातं तत्र उदाहरणरूपेण चिन्तयन्तु। परमार्थः, परमार्थः, देवालयः, देवालयः, विद्या अभ्यासः, विद्याभ्यासः, विद्या आलयः, विद्यालयः इति अकारस्य दीर्घत्वं भवति। तत्र सवर्णी अकारे परे सति। अनेनैव प्रकारेण इकारस्य उदाहरणानि सन्ति। कवीन्द्रः, कवि इन्द्रः, कवीन्द्रः, कवि ईश्वरः, कवीश्वरः, पृथ्वी इन्दुः, पृथिवी इन्दुः, मही ईशः, महीशः। अनेनैव प्रकारेण उकारस्यापि उदाहरणानि चिन्तयन्तु। भानु उदयः, भानुदयः, साधु ऊचुः, साधूचुः, साधू ऊचुः इति साधूचुः। उत्साह, वधूत्साहः, तो वधू उत्साहः, वधूत्साहः। वधूर्मिका, वधू ऊर्मिका, वधूर्मिका। अनेनैव प्रकारेण ऋकारस्यापि उदाहरणानि पश्यन्तु। पितृऋणं, पितॄणं, होत्री ऋकारः, होत्रीलिकारः, होत्रिकारः। अनेनैव प्रकारेण अन्यान्यपि उदाहरणानि सन्ति, पश्यन्तु भवन्तः। अल्पापराधः, विद्याभ्यासः, विद्याभ्यासः, मुनीन्द्रः, मधुराक्षरं, मधुराष्टकम्। अनेनैव प्रकारेण दशमी इति दशमी इति, अद्य अपि, अद्यापि, न अन्यथा, नान्यथा, गुरु उपदेशः, गुरुपदेशः। अनेन प्रकारेण बहूनि उदाहरणानि। उदाहरणानाम् अल्पीयत्वं नास्ति।
परम अस्माकं तथा चिन्तनं भवेत्। पाणिनेः दीर्घसन्धेः लोके कथम् उपयोगः, लोकार्थं किं तत्तेन सन्देशः गच्छति इति चिन्तनीयम् इति अस्माकं कक्षायामपि सन्देशः गच्छेत्। एतावदेव अस्माकं तात्पर्यम्। अनेन प्रकारेण एङ्गः पदान्तादति, एङ्गः पदान्तादति, एङ्गः पदान्तादति, पदान्तात् अति। अस्य सूत्रस्य अर्थः अस्ति पदान्तादेङ्गोति परे पूर्वरूपमेकादेशः स्यात्। पश्यन्तु भवन्तः, इदानीं पूर्वं पररूपम्, एङ्गि पररूपम् इति सूत्रम् आगतमासीत्, तत्र पररूपं भवति, अत्र पूर्वरूपं। तथा एव समाजः अस्ति, तदनुगुणमेव अस्माकं भवति। कक्षायामपि पूर्वरूपपररूपस्य बहु महत्त्वं भवति। केवलम् अध्यापकः एव सर्वं कथयति, छात्राणां पक्षतः एकः अपि प्रश्नः न समुदेति, तत्र पूर्वरूपसन्धि। केवलं शृण्वन्ति, यत् पठितं तद् गुरवे समर्पितम्, एतादृशी अपि कक्षा भवति। एतादृशी अपि कक्षा भवति यत् अध्यापकः आगत्य किमपि तथा विषयप्रतिपादनं करोति, अनन्तरं तस्मिन् विषये छात्राणां पक्षतः प्रश्नाः, समाधानं सर्वमेव आगच्छति, नूतनाभिधानमपि आगच्छति, नवं नूतनमपि आगच्छति, तर्हि तत्र पररूपसन्धि। तो कक्षायामपि सन्धेः आवश्यकता अस्ति। सन्धि विज्ञानमस्ति, सन्धि विज्ञानमस्ति। सन्धि विषयस्य अध्यापनं कक्षायामपि भवितुमर्हति। के समानवयाः, के असमानवयाः, केषां मतिः यद्यपि तथा न चिन्तनीयम्। कक्षायां यथा व्यवहारः, आदर्शः, परस्परं मित्रभावः वर्धेत्, मित्रभावः, संघटनभावः कक्षायाम् उपस्थापनीयः अस्माभिः। सन्धि, तर्हि सन्धि एव भवेत्, तत्र विद्रोहः मा भवेत् इति विचिन्त्य उपस्थापनं करणीयम्। अतः एङ्गः पदान्तादति, पदान्तात् एङ्गोति परे पूर्वरूपमेकादेशः स्यात्। पदान्त पदस्य बहु महत्त्वम् अस्ति व्याकरणशास्त्रे। परं पदं कीदृशं दायित्ववन्तं, पदं धर्मः, पदं दायित्वं। तो दायित्ववान् यः पुरुषः, दायित्ववान् यः अध्यापकः, दायित्ववान् यः शिक्षकः, दायित्ववान् यः शिक्षार्थी, स एव व्याकरणं, स एव समाजं, स एव आत्मनः जन्म सफलं कर्तुं शक्नोति। अतः पदैः अस्माकं भाव्यं। पदत्वं नाम यत्र किमपि यत्र कापि विभक्तिः नियोजिता तत्पदं भवति। यत्र किमपि प्रत्ययं समागतं सप्रत्ययं यत् शब्दं सा एव पदम्। अर्थात् यत्र पदान्तः एङ्, पदान्तात् एङ्गोति परे पूर्वरूपम् एक। पदान्त किमस्ति? यथा हरे इति पदान्तम् अस्ति, पञ्चम्यन्तं भवेत्। हरे, हरिभ्यां, हरिभ्यः। तो हरे अब, हे अथवा संबोधने अपि हे हरे अब, तो पदान्तम् अस्ति हरे अब इति। रक्ष, हे प्रभु मां रक्ष। यथा उच्यते न, रामो राजमणि सदा विजयते, रामं रमेशं भजे, रामेणाभिहता निशाचर चमु, रामाय तस्मै नमः। रामान्नास्ति परायणं परतरं, रामस्य दासोऽस्म्यहं, रामे चित्तलयः सदा भवतु मे। भो राम मामुद्धर, हे राम मामुद्धर। हे भगवन्, हे हरे, हे विष्णु, हे लक्ष्मीपति, हे श्रीपति, हे जगतपति, हे जगन्नाथ, माम रक्ष। तो हरे अब, हे विष्णु अब। तो हरे अब, विष्णु अब। अत्र हरे और विष्णु इति पदान्तम् अस्ति और एङ्गान्तमपि अस्ति। एङ् प्रत्याहारः, एङ् प्रत्याहारेण
के आगच्छन्ति एङ् प्रत्याहारे के वर्णाः एङ् प्रत्याहारे ए वर्णः ओ वर्णः ए ओ ए ओङ् इति सूत्रमस्ति। अतः एकारस्य उकारस्य ग्रहणं भवति। तो हरे इत्यत्र एकारान्तम् अस्ति, एङन्तमध्ये एङ् प्रत्याहारे अस्ति, अतः पदान्तमपि अस्ति। तथैव विष्णु इति एगन्तम् ओकारान्तमस्ति, अतः एङन्तमस्ति। अथ च पदान्तमस्ति, अत्र पदान्तत्वं विद्यते। तो पदान्तत्वम् अस्ति चेत् अत्र एकारान्त ओकारान्त एगान्त पदान्तमस्ति पदं हरे विष्णु। ततः परम् अकारान्तं पदमस्ति अव। अव इति अस्ति। अतिपरे पूर्वरूपम् एकादेशः स्यात्। तर्हि पूर्वरूपं भवति यत्र पूर्वानुसारं कार्यं भवति। पूर्ववर्णः अस्ति ए ओ, तर्हि परवर्णः अस्ति अ। तो अकारस्य सत्ता समाप्ता, एकारानुगुणं तत्र भविष्यति। तो हरेव विष्णुः इति सिद्धिः। अत्र अवग्रहः अस्ति। अवग्रहः अर्थात् एतत् कथम् एतत् किम् इति अस्ति। तो तत्र किमस्ति, चम्पापुटकन्यायेन यदि कुत्रचित् नूतनः घटः अस्माभिः स्वीक्रियते, तत्र चम्पापुष्पं प्रक्षिप्य जलं पूर्यते चेत्, पुनः जलं बहिः निष्क्रियते चेत् रिक्तं भवति। अनन्तरं पुनः जलं सामान्यम् अपि जलं वयं तत्र पूरयामः, ततः अपि सुगन्धी भवति एव। गन्धी सगन्धं घटं वयम् अनुभवामः तत्र। अनेनैव प्रकारेण अकारः यद्यपि गतः, तथापि तस्य चम्पापुटकन्यायेन तस्य उपस्थितिः गन्धः अवग्रहचिह्नम् एव तिष्ठति तत्र। अन्येपि आचार्याः अन्यत्र अन्यस्मिन् ग्रन्थे अस्य तत्रापि प्रयोगः दृश्यते, यत्र सन्धिपरिचायकमपि एतत् चिह्नम् इति मया कस्मिंश्चित् ग्रन्थे बहुत्र तत्र पठितं। यत्र दीर्घसन्धि भवति तदापि एवं विधीयते, अन्यत्र सन्धि बोधकमपि एतत् चिह्नम् अस्ति इत्यपि स्वीकरणीयम्। एवं न चिन्तनीयं यत्र अवग्रह आगता चेत् तत्र तो पूर्वरूपे एव अस्ति, एवम् अस्माकं मनसि चिन्तनं न भवेत्। यत्र अवग्रह दृश्यते तत्र पूर्वरूप एव, एवं न चिन्तनीयम्। अन्यत्रापि दृश्यते, अथवा तत्र स्वविवेकेन तत्र चिन्तनं करणीयम् अस्माभिः। अत्र तु सामान्यतया दृश्यते। तो हरेव विष्णोः इति सिद्धिः संजाता। अनेनैव प्रकारेण सूत्रम् आगतं, सर्वत्र विभाषा गोः। गोः सर्वत्र विभाषा गोः। तो लोके वेदे च ऐङन्तस्य लोके वेदे चैङन्तस्य गोरति वा प्रकृतिभावः पदान्ते। अत्र किमस्ति, अत्र वैकल्पिकमस्ति विभाषा। सर्वत्र विभाषा गो। गोपदात् गोपदमपि पदान्तमस्ति। तत्र किमस्ति, पदान्तमपि अस्ति, ओकारान्तमस्ति, अतः एगन्तत्वं जातं तत्र। तो गोशब्दात् परं यदि अति भवति, अकारः भवति चेत् तत्र प्रकृतिभावः एव भवति। प्रकृतिभावः भवति परं विकल्पेन। प्रकृतिभाव इत्युक्ते यथास्थिति, स्टे ऑर्डर। सन्धि यत्र भवति, कदाचित् एवमपि भवति, केचन उदासीनाः भवन्ति, तेषां न तु कोऽपि मित्रं, न तत्र शत्रुः, समानं मित्रं अभिमन्त्रयेवः, समानेन वा कूति समानि हृदयानि वा। तो समान भावः यत्र भवति तादृगपि अस्माकं समाजेपि सन्ति, सर्वकारेपि सन्ति, अधिकारीषु अपि भवन्ति तथा केचन। तत् मन्ये सर्वत्रैव एवं दृश्यते। तथा सत्सु अपि एवं बहवः विद्यन्ते। तत्र साधुष्वपि तथा भवन्ति केचन उदासीनाः। एकस्य सम्प्रदायस्य तु नामैव अस्ति उदासीनसम्प्रदायः।
तर्हि पाणिनिना एतत् सर्वं विचिन्त्य तथा प्रकृतिभावसन्धेः परिकल्पना कृता। सन्धेः परिणामरूपेण सन्धि यत्र भवति तत्र किमपि किमपि किं भवति, कुत्रचित् आदेशः भवति, कुत्रचित् आगमः भवति, कुत्रचित् लोपः भवति, कुत्रचित् प्रकृतिभावः भवति। तर्हि अत्र प्रकृतिभावस्य स्वरूपं द्रष्टव्यं भवद्भिः। गो अग्रम, गो अग्रम, अत्र एङ्गपदान्तादति इति सूत्रम् आगतम्। अयं कथयिष्यति। यद्यपि अत्र किमस्ति, गो अग्रम, अत्र एचो एवायावापि आगच्छति। एचो एवायावा आगत्य कथयिष्यति एचां क्रमात् एते स्युः। एचो के स्थान पर अये औ आय आओ एते स्युः, तो गो अग्रम अत्रापि पूर्वं सर्वत्र एवं भवितुमर्हति। तर्हि अत्रापि हरेव विष्णोः इत्यत्रापि तस्य प्रवृत्तिः आसीत्, परं तं सूत्रं प्रबाध्य एतत् आगति एङ्गः पदान्तादति। एङ्गः पदान्तादति कथयति, एङ्गात् परं यदि अकारः भवति तर्हि तत्र पूर्वरूपसन्धिः भविष्यति। अत्रापि गो अग्रम, अत्रापि एतत् सूत्रम् एङ्गः पदान्तादति आगच्छति। पूर्वं तु एचो एवायावाः सूत्रस्य प्राप्ति तं प्रपाद्य एङ्गः पदान्तादति इति सूत्रस्य प्राप्ति अनन्तरम् अत्र पुनः एकं नूतनं सूत्रम् आगतं सर्वत्र विभाषा गोः। गोः परे यदि भवति, अत्र गो शब्दम् एव विशेषरूपेण निर्दिष्टं। गो शब्दात् परं यदि, गो शब्दः निर्दिष्टः, गो शब्दात् परं यदि अकारः भवति चेत् तत्र प्रकृतिभावः विकल्पेन भविष्यति, अर्थात् सन्धिः न भविष्यति, कोऽपि सन्धिः अत्र न भविष्यति। अतः अत्र सर्वत्र विभाषा गोः सन्ध्याभावे प्रकृतिभावे कृते सति गो अग्रम इति एव स्थितिः। परं विकल्पेन भवति। यदा प्रकृतिभाव सर्वत्र विभाषा गोः अस्य सूत्रस्य प्रवृत्ति न भविष्यति। यदि भवति चेत् पक्षे प्रकृतिभाव और विपक्षे न भवति चेत् एङ्गः पदान्तादति इति सूत्रेण पूर्वरूपे कृते गोग्रम, गोग्रम। अत्र एवम् उच्चारणदृष्ट्या एवं पठनीयं, यत्र यद्यपि सामान्यतया अस्माकं संस्कृतसाहित्ये गुरोः उच्चारणं द्विमात्राकालिकं भवति। हरेव विष्णोव गोग्रम। तर्हि अत्र एवं चिन्ता समापतति, एवं प्रश्नः आगच्छति, एङन्तस्य इति किम्? एङन्त इति कथं पठितम्? सर्वत्र विभाषा गोः, अत्र गोशब्द इति उक्तमेव, गोशब्द भवति एव एङन्त। तर्हि किमर्थम् एङन्त इत्यस्य अत्र ग्रहणं? किमर्थं सूत्रस्य अनुवृत्त्या अस्य पदस्य आनयनं? लोके वेदे चैङन्तस्य गोरति वा प्रकृतिभावः पदान्ते, एङन्तस्य किमर्थं? तर्हि अत्र प्रश्नः समुदितः। अस्य प्रश्नस्य समाधानपक्षे अत्र पतञ्जलिना उक्तं वैयाकरणैः एकः उदाहरणः प्रस्तुतः, चित्रगु जम अग्रम। चित्रगु जम अग्रम, अत्र गो शब्द तो अस्ति, परम उकारान्तम् अस्ति, ओकारान्तं नास्ति, एङ् प्रत्याहारे नास्ति। अतः एङन्तग्रहणेन चित्रगु अग्रम अत्र प्रकृतिभावस्य अन्यस्य वा समस्या एव न भविष्यति। अत्र तु चित्रगु अग्रम इको यणचि सूत्रेण यण कृते चित्रग्वग्रम, चित्रग्वग्रम इति रूपसिद्धि भवति। अतः एङन्तग्रहणेन चित्रगु अग्रम, अत्र यद्यपि गो शब्दः अस्ति परम् एङन्त नास्ति। अतः अत्र प्रकृतिभावस्य सूत्रस्य प्रवृत्तिः एव न जाता। नो चेत् चित्रग्वग्रम इति अभीष्टं रूपम् अस्माकं न सिद्ध्येत। पदान्ते किं? पदान्ते किमर्थं पठितम्? तो पदान्ते एव था गो हो, पद के अंत में उसके उपरांत अकार हो तभी होगा, अन्यथा न भविष्यति। अतः पदान्ते है गो इति उक्तम्। अनेन सिद्ध्यति यत् अनेन प्रकारेण अस्माकं सर्वमेव अभीष्टं यद् रूपं तदपि सिद्धम्, और सर्वत्र विभाषा गोः इति सूत्रस्यपि यत् फलं यत् कार्यं तदपि जातम्।
अनेनैव प्रकारेण पदान्ते किं गो पदान्त इति अस्मिन् सूत्रे पदान्त इति पदं किमर्थम् सर्वत्र विभाषा गोः अन्यत्र उक्तं नास्य लोके वेदे चैङन्तस्य गोरति वा प्रकृतिभावः गोरति वा प्रकृतिभावः इति कथम तर्हि पदान्त कहने से तो गोः इत्यत्र न जातं गोः इति पञ्चम्यन्तं ङस् इति अस्ति न ङस् अस् गो आ गोः इति अस्ति पञ्चम्यन्तम् अथवा षष्ठ्यन्तं यद्रूप सिद्धि भवति तो अत्र सुप्तिगन्तं पदमिति सूत्रेण पद संज्ञा विभक्त्यन्त की होती है। तो अतः गो अह जो ङस् इत्यस्य अकारः शिष्यते तत्र न ये तो संपूर्ण पदस्य अत्र विसर्ग पद संज्ञान्ते गोः इति पदं पदस्य सिद्धि भवति। तो गो अह गो शब्दात् ङस् अथवा ङसि यत्किमपि स्वीक्रियते चेत् गो अस् सस्य ऋत्वे विसर्गे गो अह यदि एवं क्रियते चेत् गो शब्दात् पंचमी विभक्त्यैकवचन विवक्षायां गो ङस् इति जातम्। ङस् अनुबन्धलोपे कृते सति यत्किमपि गो अस् इति भवति। गो अस् गो अ इति स्थितौ यदि अस्मिन् सूत्रे पदान्त प्रयोगः न क्रियते चेत् सर्वत्र विभाषा गो इति सूत्रेण गोः सिद्ध्यर्थं यदा वयं यामः तो गो अनन्तरम् अह अस्ति अ तर्हि अत्रापि प्रकृतिभावस्य स्थिति समापतिष्यति। अतः तत्र पदान्त इति उक्ते सति गो इति पदान्तं नास्ति। पदान्तं तु सविभक्तिकमेव भवति। इदानीं विभक्ति तु दूरे अस्ति सिद्धि करणीया अस्माभिः गो तर्हि अत्र प्रकृतिभावः न समापतेत् इत्यर्थं पदान्त इति पाठः अत्र पठितः। अतः ङसि ङसोश्च इति सूत्रेण अकार का ङसि ङसोश्च से इति सूत्रेण अत्र किं भवति पूर्वरूपं भवति अनेन गोः शब्दस्य सिद्धिः भवति। ङसि ङसोश्च इत्यस्य स्थितिः एव न समापतेत् यदि तत्र पदान्त इति पदस्य निवेशः न क्रियेत। अतः पदान्ते एव भवति अनेन किमपि भवति चेत् तो गो अत्र गोकारान्तं तु अस्ति परं पंचमी विभक्ति निर्माण काले यदा गो शब्द तद् गो शब्द किमस्ति पदं नास्ति पदान्तं नास्ति। अतः तत्र अस्य प्रवृत्तिः न सञ्जाता। अनेनैव प्रकारेण अनेकाल सित् सर्वस्य सूत्रम् आगच्छति किम् अनेकाल सित् सर्वस्य अनेकाल सित् सर्वस्य इति प्राप्ते अनेकाल सित् सर्वस्य किं भवति अनेन सूत्रेण किं भवति अनेकाल जिस आदेश में यस्मिन् आदेश कार्ये यस्मिन् आदेशे अनेक अल अनेकाः वर्णाः भवन्ति अनेके वर्णाः भवन्ति तो अनेके वर्णाः भवन्ति तत्र किं भवति सित् सर्वस्य सकारित संज्ञक हो और संपूर्ण संज्ञक हो वह संपूर्ण स्थानी के स्थान में होता है। सिद्ध आदेश यत्किमपि सिद्ध आदेशः यः आदेशः सः सर्वस्मिन् स्थाने भवति। संपूर्ण स्थानी स्थाने यः अनेकाल सिद्ध आदेशः सः आदेशः संपूर्णस्य स्थानी यस्मिन् स्थले भवति तत्र संपूर्णस्य स्थाने भवति। यः स्थानी भवति तस्य तं स्थानिनं दूरीकृत्य अपसारयित्वा तत्र संपूर्णः सिद्धादेशः अनेकाल सिद्धादेशः तिष्ठति आगत्य। यतोहि आदेशाः कथं भवन्ति शत्रुवत् आदेशाः भवन्ति तं परित्यज्य अपसृत्य अपसारयति आगत्य असंपूर्ण स्थाने स्वयं तिष्ठति।
अनेनैव प्रकारेण अनेकाल सित् सर्वस्य सिदादेशाः सर्वादेशत्वं संपूर्ण रूपेण तत्र आगत्य तिष्ठन्ति। परम अतः परम सूत्रम आगच्छति नित्य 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 ङित् अनेकालमपि जो यत् निदादेशः भवति सित् यत् सिदादेशः कः भवति यत्र तालव्यषकारस्य संज्ञा भवति स सित् और यत्र ङकारस्य संज्ञा भवति स ङित् भवति। तो ङित् यः आदेशः सः अन्त्यस्यैव भवति। यः स्थानी तस्य अंतिम वर्ण स्थाने एव भवति। संपूर्ण स्थाने ङिद् आदेशाः न भवन्ति इति। अनेन प्रकारेण अस्माकं सूत्रम् आगच्छति अवङ् स्फोटायनस्य। किम्? अवङ् स्फोटायनस्य। तो अत्र किमस्ति? अत्र अस्माभिः चिन्तनं करणीयम्। अवङ् स्फोटायनस्य। तो अत्र किमस्ति? यत्र अनेकाल सित् सर्वस्य इति सूत्रमस्ति। अत्र किमस्ति? अनेकाल इत्यस्य उदाहरणं पश्यन्तु भवन्तः। अस्तेर्भूः किमस्ति सूत्रम्? अस्तेर्भूः इति पाणिनेः सूत्रम्। तो संपूर्ण अस् के स्थान में अनेकाल भू आदेश होगा। अनेकाल या सित जो आदेश, जिस आदेश में अनेकाल हल हो तथा जिसका सकार संज्ञक हो वह संपूर्ण के स्थान में होता है। तो अत्र पश्यन्तु भवन्तः। तो अनेकाल जो आदेश, तो अनेकाल आदेश हो गया आपका भू, अस्तेर भू, और स्थानीय हो गया अस। तो अस धातु के स्थान में अनेकाल आदेश जो है भू वो संपूर्ण के स्थान में होता है। तो ये अनेकाल का उदाहरण है। अस्तेह भू, अस्ते के संपूर्ण अस्थि के स्थान में भू होता है। अब आप सित का उदाहरण देखिए। सूत्र सित का उदाहरण है अष्टन अस है, अष्टा और अस है इस स्थान में अष्टाभ्य औस, अष्टाभ्य औस। तो संपूर्ण अष्टा के स्थान में, तो इसमें अष्टाभ्य औस जो है वो संपूर्ण अस के स्थान में सित होने से औ आदेश हो जाता है। तो जो सित है वो जस है। तो जस है या सस भी है। सस जो है वो सित है। तो उस सित के स्थान में वो अस है। तो संपूर्ण वो अस के स्थान में क्या हो जाएगा? संपूर्ण असित होने के कारण संपूर्ण जो सस है उसके स्थान में क्या हो जाएगा? औ हो जाएगा। तो औ होने से अष्टौ बनता है। अष्टा और जस है, अष्टा और सस है, तो उसमें तो संपूर्ण के स्थान में हो जाएगा। तो तो जस है या सस, तो जस के स्थान में भी अगर हम करते हैं तो अनुबंध लोप करके अस बचता है। तो अष्टा औस है। तो औस अष्टाभ्य औस। तो औस को, औस के स्थान में क्या आदेश हो जाएगा? अष्टाभ्य औस। तो औ आदेश जब होगा तो औस जो आदेश होगा तो वो जस सस के स्थान में होकर के वो अष्टौ अष्टौ बनाते हैं। तो जो आदेश जो है जो तो अनेकाल आदेश था भू, और सित आदेश है औस। तो जस और सस के स्थान में जो हम करेंगे तो संपूर्ण जस के स्थान में होगा तो औ आ जाएगा, औस आ जाएगा। अनुबंध लोप करके अष्टौ रूपिति सिद्धि भवति। अनेनैव प्रकारेण सर्वत्र चिंतनीयम्। तो ङिच्च ङिद् अनेकालमपि अन्त्यस्यैव स्यात्। ङित् अनेकाल होने पर भी अंतिम वर्णस्य स्थाने एव भवति, संपूर्णस्य स्थाने न भवति। अनेकालादेशः संपूर्णस्य स्थाने भवति, सिदादेशः संपूर्णस्य स्थाने भवति, ङिदादेशः केवलम् अंतिम वर्णस्य स्थाने भवन्ति। अतः इति चिन्तनीयम्। सूत्रमागतम् अवङ् स्फोटायनस्य अवङ् आदेशः। अवङ् आदेशः भवति यथा चिन्तयन्तु। पदान्ते इङन्तस्य गोरवङ् वाची। पदान्ते इङन्तस्य, इङन्त पदान्त में हो
अर्थात एकारांत ओकारांत पद हूँ। ततः परम यदि अचि परतः भवति, अच परे भवति चेत् विकल्पेन अवङ् आदेशः भवति। विकल्पेन भवति अत्रापि। गो अग्रम, पश्यन्तु, गो अग्रम, तो गो शब्द अस्ति, अत्र अग्रमपि अस्ति, गो अग्रम, तो पदान्ते एगन्तस्य गोः अवङ् आदेशः भवति। तो पदान्ते, तो गो शब्दः पदान्ते अस्ति, पदान्तं पदमस्ति, गो शब्दः पदमस्ति, तस्य पदस्य अन्ते एकारः अस्ति, तो एकारस्य स्थाने किं भवेत् तत्र? तो गो इति शब्दस्य पदान्ते एगन्तस्य गोः, एगन्त जो गोः उसको अवङ् आदेश हो, तो गो इत्यस्य स्थाने अवङ् आदेशः भवति चेत् अनेकाल् अस्ति अवङ्, तो अनेकाल् सित् सर्वस्य इति सूत्रेण किम् उक्तं? सम्पूर्णस्य गो इति स्थले गो स्थाने अवङ् आदेशः भवेत्। परम अनन्तरं सूत्रमागतं ङिच्च, गो अवङ् आदेशः कीदृशः अस्ति? ङिदादेशः अस्ति। तो ङिदादेशः तु अन्तिम वर्णस्य स्थाने एव भवति, तो अन्तिम वर्णः कः? ओ, तो ऊकारस्य स्थाने अवङ् इति जाते सति गवङ् अनुबन्धलोपे गव अग्रम इति अस्ति, अकास्सवर्णे दीर्घ इति सूत्रेण दीर्घे किते सति गवाग्रम इति रूपसिद्धिः भवति। परमेवं चिन्तनीयं, गो अग्रम इति स्थितिः अस्ति, अत्र एचो अयवायावा इति सूत्रेण अयादेशः अपि प्राप्यते। अनन्तरं किमस्ति? अयादेशे प्राप्ते तं प्रबाध्य एङ्गः पदान्तादति, पदान्ते एङ्गोति परे, अत्परे रहते गो अग्रम, अनेन पूर्वरूपः, पूर्वरूप संधि प्राप्यते, तो गोग्रम इत्यपि है। और सर्वत्र विभाषा गो इति सूत्रेण गो अग्रम, गो पदमस्ति, अत्र प्रकृति भावः अपि प्राप्यते, अर्थात और अनेन अवङ् स्फोटायनस्य इत्यनेन अवङ् आदेशः अपि। तो अवङ् आदेशः कीदृ? तो अवङ् आदेशः विकल्पेन भवति, प्रकृति भावः विकल्पेन भवति, और किमस्ति? पूर्वरूपः नित्यं भवति। तो पूर्वरूप तो भवत्येव गोग्रम, और अनेन अवङ्गादेशे कृते गवाग्रम इति सिद्ध्यति। तो गोग्रम प्रकृतिभावः भविष्यति, प्रकृतिभावः यदा गवाग्रम अवङ्गादेशः विकल्पेन भवति, गवाग्रम भवति चेत् गवाग्रम भविष्यति। अन्तिमम् अनेन प्रकारेण गवाग्रम और गोग्रम, गोग्रम एङ्गः पदान्तादति इत्यनेन पूर्वरूप अपि भविष्यति। अन्यथा गवाग्रम अवङ्गादेशे कृते दीर्घसन्धि गवाग्रम, पदान्ते किं गवि, तो पदान्ते किम् इति सूत्रे पदान्ते किमर्थं पठितम्? अवङ् स्फोटायनस्य इति सूत्रे पदान्ते एङन्तस्य गोरवङ् वाचि इति पदान्ते किमर्थम्? तो पदान्त इति पदग्रहणं किमर्थं? तो पदान्त ग्रहण का प्रयोजन है गो ई, इस दशा में प्रवृत्ति ना हो। गो ई गवि है, गो जमा ई गवि, तो गो ई है, ये नी का है, ये सप्तमी एकवचन का ई है, और ऐसी स्थिति में गो पदांत नहीं है। जैसे गोह में था ना, गो और ngस का आ बचा था वहां, तो गो पदांत नहीं था, इसलिए वहां वो तत्संबंधी कार्य नहीं हुए। गो ई में भी इसी प्रकार से ये अवंगादेश ना हो, इसलिए यहाँ पदांत का ग्रहण किया गया और गवि की सिद्धि हुई, अन्यथा वो गवि नहीं बनता। अनेनैव प्रकारेण अग्रे यामा इंद्रे च, इंद्रे च, इंद्र शब्द परे रहते भी चकारात् पूर्व सूत्रमेव स्वीक्रियते, अवङ्गादेशः भवति। इंद्र शब्दे परे अपि गो शब्दात् परे यदि इंद्र शब्दः भवति तदा अपि अवङ्गादेशः जायते। तो गो इंद्रः, गो इंद्रः, अत्र किं भवति? इंद्रे च इति सूत्रेण गो इंद्रः यद्यपि अस्ति, अत्र यचो अयवायावा इति सूत्रेण अयादिसन्धि प्राप्यते, तं प्रपाद्य किमस्ति?
इंद्रे च इति सूत्रेण वही इंद्र शब्द परे रहते अवंग आदेशः भवति। तो अवंग आदेश जैसे ही गो को अवंग करेंगे तो अब संपूर्ण गो के स्थान में होना चाहिए, क्योंकि अनेकाल सित सर्वस्य अवंग आदेश अनेकाल है तो संपूर्ण के स्थान में होगा। सितादेश और अनेकाल आदेश संपूर्ण स्थानी के स्थान में हों। परम अत्र सूत्रम आगतम ङिच्च ङित् आदेशः यः सः अनेकाल भूत्वापि तस्य प्रवृत्ति केवलम अंतिम वर्णे यो भवति। अतः गो इत्यस्य गकार परित्यज्य ओकार स्थाने अवंग आदेशे कृते सति गव गवंग अनुबंध लोपे गव इंद्रः इति अस्ति आद्गुण इति सूत्रेण गुणे कृते सति गवेन्द्रः इति रूपस्य सिद्धि संजायते। अनेनैव प्रकारेण आगतं दूरात् धूते च दूरात् संबोधने हूते आहूते दूरात् हूते आहूते आह्वान कृते सति दूरात् हूते दूर से दूरात् संबोधने वाक्यस्य टेः प्लुतो वा वाक्य के टी की प्लुत संज्ञा विकल्पेन भवति। वाक्यं यद् वाक्यं दूरात् संबोधने प्रयुज्यमानं यद् वाक्यं तस्मिन् वाक्ये यत् टी संज्ञकं तस्य प्लुतः भवति विकल्पेन टेः प्लुतो भवति। टी संज्ञकस्य प्लुत भावः भवति प्लुतत्वं जायते प्लुतत्वस्य प्लुत संज्ञा भवति। प्लुत संज्ञायाः फलं किम्? तो प्लुत संज्ञायाः फलं पश्यन्तु भवन्तः। प्लुत प्रगृह्या अचि नित्यं प्लुत प्रगृह्या अचि नित्यं प्लुत प्रगृह्या अचि नित्यं प्लुत भवति यत्र प्लुत संज्ञा भवति ततः परं यदि अच स्वरः भवति तदा प्रगृह्य संज्ञा भवति। तो प्लुत प्रगृह्य संज्ञा भवति। प्रगृह्य संज्ञायाः फलं किमस्ति? प्रगृह्यं यद्यत् प्रगृह्यं भवति तस्य प्रकृतिभावः भवति तत्र संध्याभावः संजायते। यथा दूरात् संबोधने वाक्यस्य टेः प्लुतो वा प्लुत प्रगृह्या अचि नित्यम् एतेचि प्रकृत्याः स्युः। प्लुत संज्ञा प्लुत प्रगृह्या अचि नित्यं यत्र यत्र एतत् सर्वं जायते तत्र अचि परतः नित्यं प्रकृतिभावः जायते। यथा प्लुत प्रगृह्या अचि नित्यम प्लुत और प्रगृह्य संज्ञक को अच के परे होने पर प्रकृति भाव हो जाता है। प्रकृति भाव यथा स्थिति ही। तो प्लुत प्रगृह्या अचि नित्यम एतेचि प्रकृत्याः स्युः। एते अर्थात प्लुत और प्रगृह्य संज्ञक को, तो प्लुत संज्ञा जहाँ हुई हो और यत्र प्रगृह्य संज्ञक जो हो, प्लुत संज्ञक और प्रगृह्य संज्ञक को अच परे रहते इन दोनों को यदि अनयोः परम अच भवति तदा अत्र प्रकृति भावः संजायते। वाक्य की टी प्लुत होकर प्रकृति भाव में बदल जाएगी। यथा अत्र पश्यन्तु भवन्तः आगच्छ आगच्छ कृष्ण अत्र गौश्चरति आगच्छ कृष्ण। अस्माकं समाजे पश्यन्तु भवन्तः अस्माकं वैयाकरणाः अस्माकं छात्राः अस्माकं ये अधीयानाः छात्राः प्रायः अन्यत्रापि भाषारूपेण ये पाठयन्ति ते स्वकीय प्रबोधने कथयन्ति यत् साम्प्रतं तु प्लुतस्य प्रयोगः एव नास्ति। यथा हिंदी भाषाभाषिणः हिंदी अध्यापकाः हिंदी विषय विशेषज्ञाः आचार्याः राष्ट्रभाषां ये उन्नयन्तः सन्ति उन्नायकाः ते कथयन्ति प्रायः अनुस्वारस्य का आवश्यकता अंतिम वर्णस्य का आवश्यकता अथवा प्रगृह्य प्लुत संज्ञायाः तो प्लुत शब्दानां प्रयोगः एव न भवति। अतः तेषां वर्णमालायां प्लुत विधानमेव नास्ति।
वर्णमालायां विधानं नास्ति तर्हि अग्रे ये काव्यं पाठयन्तः नाटकं पाठयन्तः सन्ति तदा यदि कुत्रचित् भवति अपि प्रयोगः तदापि तस्य उल्लेखं न कुर्वन्ति। परं पश्यन्तु छात्राः जानन्तु जानीयुः न वा, राष्ट्रभाषा उन्नायकाः जानीयुः स्वीकुर्युः न वा, परम् अस्माकं ये ग्वालबालाः अस्माकं गोचारणसिद्धाः अस्माकं वयं गृहे स्थित्वा सर्वदैव प्रायः प्लुतस्य प्रयोगं कुर्मः। यदि उपरि अट्टे कश्चन भवति तर्हि आवाहनं कुर्मः न, अरे सुनो जी, गाय चराने वाला, पशु को पानी पिलाने वाला, उसको सब बुलाता है। किसी गाय को रोटी देनी हो, कुत्ते को रोटी देनी हो, तो जो उसको बुलाते आवाज देते हैं, तो पुलुत का ही जहां 3 मात्रा का समय जहां भी लगा रहे हैं तत्सर्वम प्लुतत्वम। ये अरे सुनते हो जी, हैं? अनेन प्रकारेण यत्र दूरात् संबोधनं कर्तुं वयं दूर को आवाज देते हैं तथा सर्वेपि प्लुतस्य प्रयोगं कुर्वन्ति। परं दुःखास्पदम् एतत् सर्वं यदस्माकं ये जिज्ञासवः उन्नायकाः ते स्वारस्येन डिम्डिम्नादेन कथयन्ति यत् प्लुतस्य प्रयोगः एव नास्ति। किमर्थम्? अस्य अध्ययनम् अध्यापनं मा भवेत्। परम् आचार्य पाणिनेः यत्किमपि उक्तं यो पश्यामि शास्त्रे यदनर्थकं स्यात्, यत् तथा किमपि न पश्यामि यत् शास्त्रे अनर्थकं। पाणिनिना अत्र किमपि दूरात् धूते च, दूरात् भूते च, दूर से जब भी हम किसी को बुलाते हैं, जब भी कुछ उससे हम अपेक्षा रखते हैं, तो वहाँ प्लुत का ही प्रयोग होता है और हम सब करते हैं। इसका हमें अनुभव करना चाहिए और इसका प्रचार प्रसार करना चाहिए। हमें ये नहीं है कि हम ह्रस्व दीर्घ तक ही सीमित रहें। नहीं, प्लुत कौन बोलता है, कहाँ बोलता है, कब बोलता है, एतत् सर्वं वयमपि कक्षा अध्यापकापि कश्चन पृष्ठे भवति तस्य संबोधनं करोति चेत् तत्र संबोधने भवति एव प्लुत। प्लुतं विना संबोधनं सम्यक् न भवितुमर्हति। अतः अत्र दूरात् धूते च, दूरात् संबोधने वाक्यस्य टेः, वाक्य मध्ये या टी भवति स टी प्लुत संज्ञको भवति। टी टेः प्लुत संज्ञा भवति। टी मने यत्र टी वाक्यमस्ति, यथा आगच्छ कृष्ण, तो कृष्ण इत्यत्र णकारोत्तरवर्ती अकारः टी अस्ति, अस्य प्लुत संज्ञा भविष्यति। इसलिए कृष्ण, रमा, लता, मनोहर, धनुर्धर, अजय, मोहन, सोहन, गोपाल यत्किमपि वयं कुर्मः तस्य अकारस्य टी संज्ञा भविष्यति। तो आगच्छ कृष्ण, अत्र गौश्चरति, कृष्ण इत्यत्र अकारोत्तरवर्ती णकारोत्तरवर्ती या स टी, तस्य टेः प्लुत संज्ञा भवति। प्लुत संज्ञा कृते सति आगच्छ कृष्ण, अत्र स्वरः देयः त्रिमात्रिक, 3 मात्रा का समय यहाँ कृष्ण पर आपको लगाना है। कृष्ण अत्र गौश्चरति, ईदुदे द्विवचनं प्रगृह्यं, तस्य फलं किं? तो ईदुदे द्विवचनं किमस्ति? एतेजि प्रकृत्याः स्युः, प्रकृतिभाव, अत्र संधि किं भविष्यति? तो यत्र प्लुत भवति तत्र संधि न भवति। अतः दीर्घसन्धौ ह्रस्व और दीर्घस्य उदाहरणं तत्र अस्ति, प्लुतस्य नास्ति। यतोहि प्लुत यदा भवति तदा प्रकृतिभावः भवति, संध्याभावः भवति, संधि न भवति तत्र। अतः आगच्छ कृष्ण, अत्र नो चेत् दीर्घसन्धि भवेत्। अत्र परं प्लुत प्रगृह्य च नित्यं, प्लुत संज्ञक और प्रगृह्य संज्ञक, ये प्लुत संज्ञकेभ्यः और प्रगृह्य संज्ञकेभ्यः परं यदा अच भवति तदा तत्र किं भवति? प्रकृतिभाव संधि भवति, अर्थात् संधि न भवति। अर्थात् अत्र तत्र सर्वेषां बाधा एव जायते। अनन्तरम् ईदुदे द्विवचनं प्रगृह्यम्, ईदन्त, ऊदन्त, ईत्
ऊत, ईदंत, ऊदंत और एदंत, अर्थात दीर्घ ईकारांतम, दीर्घ उकारांतम, दीर्घ, हाँ अच्छा, एकारांतम यत् किमपि भवति द्विवचनम, यत् द्विवचने यत् पदम एकारांतम, द्विवचने यत् पदम उकारांतम, द्विवचने यत् पदम एकारांतम भवति तत्र प्रक्रिय संज्ञा भवति। यथा हरि शब्दस्य द्विवचने किं भवति? हरिः, हरी, हरयः। विष्णु शब्दस्य विष्णुः, विष्णु, विष्णवः। गंगा, गंगे, गंगाः। तर्हि अत्र शब्दत्रयमेव अस्ति, हरि, विष्णु, गंगा। तो द्विवचनान्तं हरि इति कारान्तम् अस्ति, एतौ, हरि एतौ। तो द्विवचनान्तं यत् किमपि अस्ति, अत्र हरि एतौ इति अस्ति, अत्र संधि किं प्राप्यते? इको यणचिति सूत्रेण यण प्राप्यते। परं तस्य तं प्रबाध्य ईदूदे द्विवचनं प्रगृह्यम् इति सूत्रेण कथितं। यद् ईकारान्तं यद् द्विवचनं तत् प्रगृह्य संज्ञं प्रकृतिभाव प्रगृह्यं स्यात्, उसकी प्रगृह्य संज्ञा हो जाती है। और प्रगृह्य संज्ञा का फल किम? प्रगृह्य संज्ञायाः फलं किम? प्रकृतिभाव पुलुत् प्रगृह्य अचि नित्यं। प्रगृह्य संज्ञात् परं यद् अचि भवति तदा तत्र किं भवति? प्रकृतिभावः भवति। तो प्रकृतिभाव संधि। विष्णु इमौ अत्रापि, विष्णु इमौ अत्र इको यणचिति सूत्रेण उकारस्य स्थाने वकारे प्राप्ते परम ईदूदे द्विवचनं प्रगृह्यम् इत्यनेन कथितं। तं प्रपाद्य यदत्र तो प्रगृह्य संज्ञा भविष्यति। और प्रगृह्य संज्ञायाः फलं किम्? प्रगृह्याचि नित्यम् इति सूत्रेण प्रकृतिभावः संध्याभावः। अनेनैव प्रकारेण गंगा अमु अत्र दीर्घसन्धि प्राप्ता कासवर्णे दीर्घा इति सूत्रेण। परम गंगे अमु अत्र इको यणचि, हाँ अस्तु, गंगा नहीं, गंगा गंगे द्विवचनान्तं, गंगे एकारान्तम् अस्ति। अत्रापि एचो एवा यावा इति सूत्रेण अयादि संधि प्राप्यते। तं प्रबाध्य किं भवति? तं प्रबाध्य ईदूदे द्विवचनं प्रगृह्यम् इति सूत्रेण प्रगृह्य संज्ञायां सत्यां प्लुत् प्रगृह्याचि नित्यम् इति सूत्रेण प्रकृतिभावे कृते सति तत्र सर्वत्रैव हरि एतौ, विष्णु इमौ, गंगे अमु इति प्रकृतिभाव संधि संजाता, अर्थात् संध्याभावः संजातः, संजाता। अनेन प्रकारेण सूत्रमस्ति अदसो मात्, अदसो मात्। तो अदसो मात् अस्मात् परावीदूतौ प्रगृह्यौ स्तः। अदस् शब्द से अस्मात्, अस्मात् अदस् शब्दात् अदसो मात्, है ना, अदसो मात। तो मकारांत जो अदस शब्द, अदसो मात, अस्मात् परावीदूत, अस्मात् परौ ईदूतौ प्रगृह्यौ स्तः, अस्मात् अदस शब्दात्। तो अस्मात् अर्थात अदस शब्दात्, तो अदस शब्दात् मकारांत अदस शब्द से पर ईकार और उकार की प्रगृह्य संज्ञा होती है। तो अदस शब्द जो मकारांत जो अदस शब्द, अदसो मात्, अदस शब्दात् कीदृक् अदस शब्दः? तो मकारांतम यत् अदस शब्दः, अदस शब्दः अस्मात् परावीदूतौ, तस्मात् परैव ईदूतौ। यदि ततः परम ईकारांत और उकारांत हैं, ईदूतौ, ईमात् अदस शब्दः मकारान्तः यः अदस शब्दः, सः अदस शब्दः कीदृशः? कीदृक् अदस शब्दः? ईकारान्तौ और उकारान्तौ यत् अदस शब्दौ, तत्र किं भवति? तत्रापि प्रगृह्य संज्ञा संजायते। अस्य अयं भावार्थः अस्ति। अमी ईशा किमस्ति? अदस शब्द अस्ति, अदस शब्द अस्ति, परम अदस शब्दस्य अत्र मकारान्तं रूपम् अस्ति अम्, तत्र ईकारान्तमपि जातम्। अस्मात् परावीदूतौ प्रगृह्यौ एतौ स्तः। मकारांत अदस शब्द से पर इकार और उकार की प्रगृह्य संज्ञा होती है। अमीसाः अत्र इत्यस्यां दशायां मकारांत अदस शब्द अम, अतः परम ईकारः प्रगृह्य संज्ञकं संजायते।
तो अत्र अमी यस् अधः शब्द है प्रथमा विभक्तौ एकवचनस्य रूपम् अस्ति अमी। तो अत्र किमस्ति अमु आसाते अमी ईशाः। तो अमी ईशाः ईकारस्य ईकारान्तम् अस्ति अमी शब्द तस्य किमस्ति प्रक्रियसंज्ञा ईकारस्य संजाता प्रक्रियसंज्ञायां फलं प्रक्रियसंज्ञायाः फलमस्ति पुलुत् प्रक्रिया च नित्यं प्रकृतिभावः। अर्थात् अमी ईशा अत्र दीर्घसन्धि अकस्सवर्णे दीर्घ इत्यनेन दीर्घस्य तत्र प्राप्तिः आसीत् दीर्घसन्धि भवेत् तत्र परं तं प्रबाद्य अधसोमातिथि सूत्रेण अस्मात् पराविदु अधः शब्द मकारान्त अधः शब्दात् परं यदि ईकारः भवति तस्य ईकारस्य प्रक्रिय संज्ञा संजाता और प्रक्रिय संज्ञायां सत्यां प्लुत् प्रक्रिया च नित्यमिति सूत्रेण प्रक्रिय भावे कृते अमी ईशात्र संध्यभावः। तथैव रामकृष्णावमु आसाते रामकृष्णौ अमु। तो अमु अधः शब्दस्य रूपमस्ति अमु अमु यत् अत्रापि तथैव अस्ति। तो अमु अत्रापि तथैव अस्ति अतः उकारान्तमस्ति अत्रापि अतसोमातिथि सूत्रेण उकारस्य प्रक्रिय संज्ञायां सत्यां प्लुत् प्रक्रिया च नित्यमिति सूत्रेण प्रकृतिभावे रामकृष्णावमु आसाते। अत्र उक्तं मात् किम् अत्र अधसो मात् इत्यत्र मात् इति अधसो एतावदेव पर्याप्तं। किमर्थं मात् इति पदं? तो मात् किम तो कहते अमुकेत्र अधः शब्द से अमुके भी बनाया है अमुके भी, लेकिन अत्र मकारांतम नास्ति अतः अधः शब्द में अमुके मात् किम अमुकेत्र मकार से परे हो। ऐसा क्यों? तो मकार से परे अत्र एकार ईकार कुछ नहीं है अमुके है, अमुके है तो ककारात् परम अस्ति स्वरः अतः अत्र अधसो मात् अत्र मात्र कथनेन तस्य प्रक्रिया संज्ञा न भवति। तो अकार अत्र विशेष रूपेण एवमेव चिंतनीयम् अधसो मात् अधः शब्द जो हो उसके मकार से परे अधः शब्द के मां से परे यदि ई और उ हों तो उनकी प्रक्रिया संज्ञा होती है। तो अत्र अधः शब्द से परे अमु है अमी है मकारात् परम एव ईकारः मकारात् परम रामकृष्णावमु इत्यत्र उकारः परम अमुके अत्र मकारात् परम उकारः अस्ति तत्र ईकारः नास्ति उकारः नास्ति ह्रस्व उकारः अस्ति भवतु तावत् अत्र अमुके एकारः अस्ति चेत् ककारात् परम् अस्ति अमुके अतः अत्र मात् किं मकारात् परे यदि भवति तदा एव भवति। अतः अनेन प्रकारेण अत्र एतावदेव निर्दिष्टमस्ति यत् मकारात् परं तो मकारात् परं मात् किम् इति सिद्ध्या अनेन कृते मात् किम् इति युक्तेन अत्र अमुकेत्र अत्र इति वचनेन मात् किम् इति वचनेन सूत्रे सन्निवेशेन अमुकेत्र अत्र प्रकृतिभावः न जाता प्रकृति संज्ञा न भवति प्रकृतिभावं विना प्रकृतिभावः न जाता। अतः अमुके अत्र अत्र किमस्ति एङ्गः पदान्तादति इति सूत्रेण पूर्वरूपे कृते अमुकेत्र इति सिद्धि सज्जायते। चादयो सत्वे चादयः अद्रव्यार्थाश्चादयो निपाताः स्युः पूर्वं भवद्भिः तथापि पठितं उपसर्गादीनां विषये पठितम्। इदानीं चादयो सत्वे प्रादि निपातानां विषये निपाताः द्योतकाः भवन्ति। तो अनेनैव प्रकारेण निपाताः के भवन्ति निपतन्ति ते निपाताः निपतन्ति इति निपाताः अद्रव्यार्थाश्चादयो अद्रव्यार्थाः न तु द्रव्यार्थाः। तो प्रादयः द्रव्य भिन्न अर्थ में द्रव्यार्थ भिन्न द्रव्य भिन्न अर्थ में द्रव्या चादयो असत्वे चादयो असत्वे द्रव्य भिन्न अर्थ में वर्तमान च आदि की निपात संज्ञा हो। च आदि अव्यय प्रकरण में अव्यय प्रकरणे एतेषां परिगणनं भविष्यति। चादयो असत्वे
असत्वे द्रव्य भिन्न अर्थ में, द्रव्य भिन्न अर्थे और वर्तमान यद वर्तमानम द्रव्य भिन्न अर्थे यद वर्तमान चादयः तेषां निपात संज्ञाः ते निपात संज्ञकाः भवन्ति। अद्रव्यार्थाः द्रव्य भिन्न अर्थ वाचकाः ये चादयः तेषां सर्वेषां निपात संज्ञाः भवन्ति। अर्थात् ते चादयः निपात संज्ञकाः भवन्ति। प्रादयः एतेपि तथा। प्रादयः प्र आदियों की भी निपात संज्ञा होती है। यद्यपि क्रिया योगे है ते प्रादय उपसर्ग संज्ञकाः भवन्ति इति पठितम्। इदानीं प्रादयः एतेपि तथा अर्थात् अद्रव्यार्थवाचकाः ये प्र आदयः तेषामपि निपात संज्ञा भवति। अनेनैव प्रकारेण प्रादयः एतेपि तथा निपात एकात् अनाङ् निपात एकात् अनाङ् अनेन प्रकारेण अस्तु तावत् भवद्भिः अस्माकम् अस्मिन् प्रयासे यः सहयोगः प्रथितः भवतां विचाराः अपि समादरणीयाः एव। अतः सुविचारान् यच्छन्तु। अस्मिन् अभिनवव्याकरणप्रशिक्षणे भवतां हार्दम् अभिनन्दनम्। अथ च भवतां ये विचाराः सुविचाराः तेषामपि सम्माननार्थम् अस्माकम् अनवरतं प्रतीक्षायाम् अहमस्मि, वयं स्मः। परस्परम् एकः एव समाधानम्, एकः एव परिवर्तनं कर्तुं न समर्थाः। अतः भवन्तः मया सह आगत्य किमपि अभिनवं कर्तुम्, अस्माकं राष्ट्रे, अस्माकं शिक्षाजगति शिक्षायाः प्रस्तुतिः कथं भवेत् इति अस्माकं सर्वेषां दायित्वमस्ति। केवलम् अहम् अध्यापकः, अहं प्राध्यापकः, वयम् उच्चपदेः उच्चपदं सम्प्राप्य अस्माकं पदं किमपि तथा न भवति, पदेन किमपि न भवति। पदं तु कार्यं कर्तुमस्ति। यः कार्यं करोति केवलं तथा न भवेत्। केवलं पदं प्राप्य अस्तु सुखसौविध्यं, तथापि सुखसौविध्यमपि नास्ति, केवलं मनसि एव चिन्तनमस्ति। तथा सुखसौविध्यं तु तथा अस्ति यदस्माकं जीवनमिदं राष्ट्राय इदं न मम, इदं शिक्षासमाजाय इदं न मम, इदं सर्वविधसमाजाय इदं न मम। अतः अस्माकं तु तावदेव चिन्तनमस्ति, यथा तथा परिवर्तनं भवेत्। यथा अस्माकं शिक्षायाः उद्देश्यं किमस्ति? शिक्षायाः उद्देश्यमस्ति अस्माकं मनोसंरचना, मानसिकं यत् चिन्तनम् अस्माकं समाजे किमस्ति इदानीं, हाय नौकरी सरकारी, वो भी सरकारी, सरकार विशिष्टत्वं यत् पदं नौकरी तदा तस्य अपेक्षा अस्ति। तो वयं 133 करोड़ इति संख्याकाः जनाः सर्वकारे के भविष्यन्ति, अथ च व्यक्तिगतसमाजेपि के भविष्यन्ति। अतः अस्माकं तथा चिन्तनं सर्वकारीं शिक्षाम् उद्देशीकृत्य यत् शिक्षणं प्रशिक्षणं भवति, तत् शिक्षणं प्रशिक्षणम् अस्माकं मनोबलाय अलम्, अर्थात् पर्याप्तं न। अलमिति पर्याप्तं, परम् अत्र अस्माकं तात्पर्यमस्ति तत् पर्याप्तं न। अस्माकं शिक्षणम् अस्माकं ज्ञानसंवर्धनाय भवेत्, अस्माकम् आत्मनः प्रतिष्ठार्थं भवेत्, आत्मनः समाजस्य कथम् उन्नतिः भवेत् इत्येतदर्थम् अस्माकं सर्वाणि कार्याणि अहर्निशं यदि भविष्यन्ति तर्हि अस्माकं समाजे ये अस्माकं भारतस्य भविष्यं चिन्तयन्तः, अर्थात् चिन्तयितुं येषां शिरसि दायित्वम् आगमिष्यति,
तेषां मनस्थितिः कथं राष्ट्राय भवेत् इति अस्माकं चिन्तनं भवेत्। किं भवति, एकः एवं चिन्तयति बस केवलं मम एव नियुक्तिः सर्वकारे भवेत्, तर्हि इदानीं किं भवति, मया यत्र कुत्रचिदपि कार्यं कृतं तत्र अस्माभिः ततः निवृत्तो भूत्वा अर्थात् सेवा निवृत्ताः ये भवन्ति ते कथं किं किं कृतवन्तः, कथं तेषां समाजे जागरणं, तेन समाजे जागरणं कृतं, के तेषाम् एकः गतः, पदचत्वारि स्थापितानि, एवं विचिन्त्य यदि अस्माकं प्रयासः, अस्माकं कार्यसंरचना, अस्माकं लक्ष्यम्, अस्माकम् उद्देश्यं भविष्यति चेत् वरम्। नो चेत् अहं तु गमिष्यामि, अग्रे यत्किमपि भविष्यति तद् भविष्यति, अतः तदपि पदं रिक्तं, ततो स्वयं नष्टः परान्नाशयति इति भावः न भवेत्। अस्माकं यदि कुत्रचिदपि कस्मिंश्चिदपि विषये कस्यापि विषयस्य विशेषज्ञः यदि विषयनिमित्तं कार्यं करोति चेत् विषयस्य अभिवृद्धिः अवश्यं भविष्यति। केवलम् आत्मविकासाय यदि करोति चेत् विषयस्य वृद्धिः भवितुं नार्हति। केवलं स्वार्थभावेन यः करोति सः विषयेन सह अपि न्यायः कर्तुं न प्रभवति। अतः अस्माकं सर्वेषां दायित्वमस्ति यत् अस्माकं शास्त्राणां प्रचारः भवेत्। शास्त्राणां प्रचारः भवति चेत् तपस्विनः भविष्यन्ति, तपस्विनः भविष्यन्ति चेत् ज्ञानिनः भविष्यन्ति, ज्ञानिनः भविष्यन्ति चेत् दिशापरिवर्तनं, राष्ट्रपरिवर्तनं, विश्वपरिवर्तनं सर्वमपि वयं कर्तुं सक्षमाः भविष्यामः इति धिया अस्माकम् अध्ययनम्, अस्माकम् अध्यापनम्, अस्माकं समाजसेवा, अस्माकं जनसम्पर्कः सर्वप्रकारेण भवेत् चेत् वरम् इत्युक्त्वा बहुकालः स्वीकृतः। भवतां सर्वेषां पौनः पुण्येन अभिवादनं कृत्वा विरमामि। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शान्तिः शान्तिः शान्तिः।